लक्ष्मी कनक दुर्गा नामदेश सह कुटुंबानां धन्वंतरी गोत्रोद्भवस्य प्रभु नामदेश धनपत्न्यः विजयलक्ष्मी नामदेश चिन्ना प्रतिगोत्रोद्भवस्य नागराजु नामदेस्य महेश नामदेस्य सह कुटुंबानां कौन्यत गोत्रोद्भवस्य मंगलगिरि फणिधर कुमार नामदेस्य धनपत्न्यः सुजाता नामदेस्य वेंकट नागसाई जोशिका नामदेश सहकुटुंबानां कौन्यस्गोत्रोद्भवस्य राविपाटी प्रसाद नामदेयस्य धर्मपत्न्यः पूर्णावती नामदेयस्य सहकुटुंबानां मार्कंडेय गोत्रोद्भवस्य श्रीनिवासराव नामदेयस्य धर्मपत्नी लक्ष्मी नामदेयस्य सहकुटुंबानां पशुनील गोत्रोद्भवस्य वेंकट भवन नामदेयस्य धर्मपत्नी सुनीता देवी नामदेयस्य सह कुटुंबानां ब्रह्मरुचि गोत्रोद्भवस्य रमेश कुमार नामदेयस्य धर्मपत्न्याः विद्या नामदेयस्य सह कुटुंबानां देशक्ल गोत्रोद्भवस्य नागेश्वरराव नामदेयस्य धर्मपत्न्याः राज्यलक्ष्मी नामदेयस्य सह कुटुंबानां श्रीवत्स गोत्रोद्भवस्य रघु कुमार नामदेयस्य निम्मराजु शेष कुमार नामदेयस्य धर्मपत्न्याः धनलक्ष्मी नामदेयस्य रास्य नामदेयस्य सह कुटुंबानां पेरुमाल गोत्रोद्भवस्य ओम कवि नामदेयस्य धर्मपत्न्याः रत्तम्मा नामदेयस्य सह कुटुंबानां मुदनाल गोत्रोद्भवस्य वेंकटेश्वर रेड्डी नामदेयस्य धर्मपत्न्याः कोण्डम्म नामदेयस्य सह कुटुंबानां पुनकशिल गोत्रोद्भवस्य नारायणं नागकोटेश्वरराव नामदेयस्य धर्मपत्नी कनकदुर्गा नामदेयस्य सह कुटुंबानां भारद्वाज गोत्रोद्भवस्य स्वातिश्री नामदेयस्य सह कुटुंबानां मूलकुल गोत्रोद्भवस्य नागमल्लेश्वरराव नामदेयस्य धर्मपत्नी लोकेश्वरी नामदेयस्य सह कुटुंबानां प्रवीणपाल गोत्रोद्भवस्य सज्जा शिवनागेश्वरराव नामदेयस्य धर्मपत्नी नागमल्लेश्वरी नामदेयस्य सह कुटुंबानां क्षीरकुल गोत्रोद्भवस्य वेंकट सत्य श्रीनिवास कुमार नामदेयस्य सह कुटुंबानां गोत्रं चंद्रगुप्त महर्षि गोत्रोद्भवस्य रमेश बाबू नामदेयस्य धर्मपत्न्याः रोहिणी नामदेयस्य सह कुटुंबानां वशिष्ठ गोत्रोद्भवस्य चिरंजीवी राजू नामदेयस्य धर्मपत्न्याः वेंकट सुब्बलक्ष्मी नामदेयस्य सह कुटुंबानां धनुंजय गोत्रोद्भवस्य कोत्तपल्ली श्रीनिवास नरसिंह राजू नामदेयस्य धर्मपत्नी श्वेता नामदेयस्य सह कुटुंबानां मैत्रेय गोत्रोद्भवस्य सूर्य वेणुगोपाल श्रेष्ठी नामदेयस्य धर्मपत्न्याः कृष्णकुमारी नामदेयस्य ध्रुव राम संपत् कुमार नामदेयस्य सह कुटुंबानां सह कुटुंबानां नागुल गोत्रोद्भवस्य अप्पुल सूरी नामदेयस्य धर्मपत्न्याः कांतम्म नामदेयस्य सह कुटुंबानां विभाज गोत्रोद्भवस्य जव्वादी दुर्गाराव नामदेयस्य धर्मपत्न्याः बालमल्लिकांबिका नामदेयस्य सह कुटुंबानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं सह कुटुंबास्य చెప్పండి सह कुटुंबानां मम जन्म लग्न वशात् नाम लग्न वशात् जन्म नक्षत्र वशात् नाम नक्षत्र वशात् जन्म राशि वशात् नाम राशि वशात् जन्मांश वशात् नामांश वशात् अष्टक वर्ग वशात् वेद वशात् वाम वेद वशात् अंगग्रह
వశాత్ వశాత్ భావగ్రహ భావగ్రహ వశాత్ వశాత్ పక్షబల లక్షబల వశాత్ వశాత్ మాసబల మాషబల వశాత్ వశాత్ ఋతుబల ఋతుబల వశాత్ వశాత్ ఐనబల ఐనబల వశాత్ వశాత్ సంవత్సర బల సంవత్సర బల వశాత్ వశాత్ యజ్ఞ లగ్న హోర ఘోర త్రేకాన త్రికాన నవాంశ నవాంశ ద్వాదశాంశ ద్వాదశాంశ త్రింశాంశ త్రిశాంశ అనులోమ అనులోమ విలోమ విలోమ దశ దశ